लिब्रियोफिस इम्प्रेस् चित्रस्य वस्तुनः च निवेशनम् इत्यस्मिन् पाठे स्वागतम्। पाठेऽस्मिन् पठामः प्रस्तुतौ चित्रस्य वस्तुनः च निवेशनम्, तयोः प्रारूपणम्, प्रस्तुतौ तस्याः बहिर्च परिसन्धिनिर्माणं, तालिका निवेशनं च। अत्र वयम् उबुन्तु लिनक्स 10.4 लिब्रियोफिस सम्पुटसंस्करणं 334 च उपयुञ्ज्महे। जालगवेषक सङ्केतस्थले पटले दर्शितं URL टङ्कयतु। इदं चित्रं प्रकटयेत्। अधुना चित्रं दक्षिणेन नुदतु। सेव् इमेज एस् ऑप्शन चिनोतु। एकः संवादपिटकः उद्घटेत्। नेम क्षेत्रे opensource-bart.png आदावेव दृश्यमानमस्ति। अहं डेस्कटॉप स्थानं चिनोमि। सेव् पिञ्जं नुदामि च। अस्माकं सैम्पल इम्प्रेस् प्रस्तुतिम् उद्घाटयामः, या अस्माभिः पूर्वं रक्षिता आसीत्। अधुना वयं पश्यामः अस्यां प्रस्तुतौ चित्रं कथं निवेशनीयम् इति। मुख्यमेनुतः इन्सर्ट् नुदतु, ततश्च पिक्चर नुदतु। अधुना फ्रॉम् फिले पर्यायं नुदतु। एकः संवादपिटकः उद्घटति। धारिकां चिनोतु, यस्याः भवान् चित्रं निवेशयितुम् इच्छति। अहं डेस्कटॉप धारिकां चिनोमि। अधुना निवेशनार्थं इष्टं चित्रं चिनोतु। ओपेन पिञ्जं नुदतु च। चित्रम् अवसर्पिण्यां निवेशितं भवति। परिवर्तनानि अपाकुर्मः। चित्रनिवेशनार्थम् अन्यमार्गं प्रदर्शयामि। इन्सर्ट् तथा च स्लाइड् नुदित्वा ओवरव्यू नाम्नः अवसर्पिण्याः अनन्तरं नूतन अवसर्पिणीं निवेशयतु। टाइटल लेखनपिटकं नुदतु। ओपेन सोर्स फनी इति शीर्षकं लिखतु। केन्द्रभागे चित्रकचतुष्टययुत लघुपिटकं लक्षयतु। इदं इन्सर्ट् टूलबार अस्ति। इन्सर्ट् टूलबार तः इन्सर्ट् पिक्चर चित्रकं नुदतु। चित्रं चिनोतु। ओपेन पिञ्जं नुदतु च। लक्षयतु यत् निविष्टं चित्रं प्रायशः सर्वाम् अवसर्पिणीं व्याप्नोति। भवान् प्रथमं चित्रं नुदित्वा नियन्त्रकबिन्दून् च सम्परिवर्त्य चित्रस्य आकारमानं च परिवर्तयितुं शक्नोति। तथैव वयम् अस्मत् प्रस्तुतौ वस्तूनि अपि निवेशयितुं शक्नुमः, यथा पटान्, चलच्चित्रखण्डान् च। एताः सर्वाः शक्यताः निरीक्षताम्। अधुना परिसन्धिनिर्माणं पठामः। परिसन्धानं भवन्तम् एकस्याः अन्य अवसर्पिणीं प्रति गमनं, प्रस्तुतितः जालपर्णस्य प्रलेखस्य वा उद्घाटनं सहजम् अनुमनुते। प्रथमं वयं पश्यामः प्रस्तुत्या सह परिसन्धानं कथम् इति। ओवरव्यू नाम्नः अवसर्पिण्याः अनन्तरं नूतन अवसर्पिणीं निवेशयतु। टाइटल नुदतु। टेबल ऑफ कंटेंट्स इति टङ्कयतु। बॉडी लेखनपिटकं नुदतु। उत्तरवर्ती अवसर्पिणीनां शीर्षकाणि च इत्थं टङ्कयतु। ओपेन सोर्स फनी, द प्रेजेंट सिचुएशन, डेवलपमेंट अप टू प्रेजेंट, पोटेंशियल अल्टरनेटिव्स, रिकमेंडेशन। डेवलपमेंट अप टू प्रेजेंट इति पंक्तिं चिनोतु। इन्सर्ट् तथा च हाइपरलिंक नुदतु। अनेन परिसन्धि संवादपिटकः उद्घटेत्। वामफलके डॉक्युमेंट चिनोतु। ततः टार्गेट इन डॉक्युमेंट क्षेत्रस्य दक्षिणस्थपिञ्जं नुदतु। अस्यां प्रस्तुतौ विद्यमाना अवसर्पिणीनां सूचिः उद्घटति। सूचितः डेवलपमेंट अप टू प्रेजेंट नाम्नः अवसर्पिणीं चिनोतु। एतत् सूच्याम् अप्लाई पिञ्जं ततश्च क्लोज पिञ्जं नुदतु। पुनः परिसन्धि संवादपिटके अप्लाई पिञ्जं ततश्च क्लोज पिञ्जं नुदतु। अवसर्पिण्यां कुत्रापि नुदतु। यदा भवान् लेख्योपरि कर्सर परिसर्पयति, तदा कर्सर निर्दिशति हस्ते परिवर्तते, इत्युक्ते परिसन्धानं यशस्वी आसीत्। परिसन्धियुतलेख्यस्य नोदनं भवन्तं सम्बद्ध अवसर्पिणीं प्रति नयति। अन्यप्रलेखं परिसन्धातुं टेबल ऑफ कंटेंट्स अवसर्पिणीं प्रति गच्छामः। अधुना अन्यं पदं योजयतु। एक्सटर्नल डॉक्युमेंट इति। पंक्तिं चिनोतु। ततः इन्सर्ट् ततः च हाइपरलिंक नुदतु। वामफलके डॉक्युमेंट चिनोतु। प्रलेखसङ्केत क्षेत्रस्य दक्षिणे फोल्डर चित्रकं नुदतु। प्रलेखं चिनोतु यं भवान् परिसन्धातुम् इच्छति।
वयं रेज्यूमे ओडीटी चिनुमः यत् अस्माभिः राइटर मालिकायां निर्मितम् अस्ति। ओपेन पिञ्जं नुदतु च। हाइपरलिंक संवादपिटके अप्लाई पिञ्जं ततश्च क्लोज़ पिञ्जं नुदतु। अवसर्पिण्यां कुत्रापि नुदतु। यदा भवान् लेख्योपरि कर्सर परिसर्पयति तदा कर्सर निर्दिशति हस्ते परिवर्तते इत्युक्ते परिसन्धानं यशस्वी आसीत्। परिसन्धियुतलेख्यस्य नोदनं भवन्तं सम्बद्ध प्रलेखं प्रति नयति। अस्मिन् सन्दर्भे इदमस्मान् resume.odt प्रति नयेत्। जालपर्णस्य परिसन्धानं यथावत् करणीयम्। प्रस्तुतेः अन्ते नूतनाम् अवसर्पिणीं निवेशयतु। Essential Open Source Software इति शीर्षकं लिखतु। बॉडी लेखनपिटके Ubuntu LibreOffice इति टङ्कयतु। लेख्ये द्वितीयपङ्क्तिं चिनोतु, ततः Insert, ततः च Hyperlink नुदतु। वामफलके Internet चिनोतु। Hyperlink Type मध्ये Web चिनोतु। टार्गेट क्षेत्रे www.libreoffice.org टङ्कयतु। हाइपरलिंक संवादपिटके अप्लाई पिञ्जं नुदतु, ततः च क्लोज़ पिञ्जं नुदतु। अवसर्पिण्यां कुत्रापि नुदतु। अधुना यदा भवान् लेख्योपरि कर्सर परिसर्पयति तदा कर्सर निर्दिशति हस्ते परिवर्तते इत्युक्ते परिसन्धानं यशस्वी आसीत्। अधुना परिसन्धियुतलेख्यस्य नोदनं भवन्तं सम्बद्ध जालपर्णं प्रति नयेत्। पङ्क्तिस्तम्भयोः सामग्रीं व्यवस्थापयितुं तालिकाः उपयुज्यन्ते। अधुना लिब्रियोफिस इम्प्रेस् मध्ये तालिका कथं निवेशनीया इति पठामः। अवसर्पिणी फलकात् डेवलपमेंट अप टू द प्रेजेंट नाम्नः अवसर्पिणीं चिनोतु। लेआउट सेक्शन तः टास्क्स फलके टाइटल एंड टू कंटेंट चित्रकं चिनोतु। वामभागस्थ लेखनपिटके लेख्यं चिनोतु। फॉन्ट आकारं 26 इति एवं न्यूनीकरोतु। दक्षिणभागस्थ लेखनपिटके केन्द्रस्थ इन्सर्ट् टूलबार तः इन्सर्ट् टेबल चित्रकं नुदतु। उत्सर्गेण स्तम्भानां संख्या 5 इति आविर्भवति। पङ्क्तीनां संख्या च 2 इति आविर्भवति। वयं स्तम्भसंख्यां 2 पङ्क्तिसंख्यां 5 इति लिखामः। ओके पिञ्जं नुदतु। तालिकां वितनुमः येन लेख्यं पठ्यं भवेत्। तालिकायाम् इत्थं सामग्रीं निवेशयतु। इम्प्लिमेंटेशन इयर एंड परसेंटेज 2006 10%, 2007 20%, 2008 30%, 2009 40%। अधुना हेडर रो इत्यस्य फॉन्ट स्थूलं कुर्मः। लेख्यं मध्यभागे आनयामः च। तालिकायाः वर्णं परिवर्तयितुं प्रथमं सर्वं लेख्यं चिनोतु। टास्क्स फलके टेबल डिजाइन तः तालिका प्रकारं चिनोतु। अहम् एनं चिनोमि। पश्यतु तालिका इदानीं कथं दृश्यते। अत्र अस्माकम् इदं ट्यूटोरियल् समाप्यते। अस्माभिः पठितं संक्षेपेण चित्राणां निवेशनं तत् प्रारूपणं च। प्रस्तुतौ तस्याः बहिः च परिसन्धिनिर्माणं तालिका निवेशनं च। व्यापकपरीक्षा नूतनां प्रस्तुतिं निर्मातु। तृतीय अवसर्पिण्यां चित्रं निवेशयतु। चतुर्थ अवसर्पिण्यां पङ्क्तिद्वयस्य स्तम्भत्रयस्य च तालिकां निर्मातु। तालिकायाः पङ्क्तिस्तम्भयोः द्वितीये भागे स्लाइड 3 इति टङ्कयतु। तृतीय अवसर्पिण्या सह च इदं लेख्यं परिसन्दधातु। अधस्तनसन्धाने उपलब्धं चलच्चित्रं पश्यतु। इदं स्पोकेन ट्यूटोरियल् प्रकल्पं संक्षेपयति। यदि भवत्सविधे उत्तमं बैंडविड्थ नास्ति तर्हि अवारोप्य तद् द्रष्टुं शक्यम्। स्पोकेन ट्यूटोरियल् गणः स्पोकेन ट्यूटोरियल्स् उपयुज्य कार्यशालाः आयोजयति। ऑनलाइन परीक्षाम् उत्तीर्णेभ्यः प्रमाणपत्रम् अपि ददाति। कृपया अधिकज्ञानार्थं spoken-tutorial.org सम्पर्कं करोतु। स्पोकेन ट्यूटोरियल् इति टॉक टू अ टीचर प्रकल्पभागः। असौ नेशनल मिशन ऑन एजुकेशन थ्रू ICT MHRD भारतसर्वकारेण साहाय्यीकृतः। अस्य अधिकज्ञानं spoken-tutorial
www.ecom.org/nmeict-intro इत्यत्र उपलभ्यते। एतत् पाठार्थं घाग नन्दिन्या योगदानं कृतम्। सम्पर्कार्थं धन्यवादाः।